श्री पंचमुखी हनुमत कवच का पाठ करने के पश्चात श्री रामदूत, भक्तवत्सल, अशरण शरण, संकट मोचन श्री हनुमान जी की प्रसन्नता के लिए श्री एकमुखी हनुमत कवच का पाठ करने का विधान है। श्री हनुमान जी का पंचमुख स्वरूप उनका आध्यात्मिक रूप है। श्री राम भक्त श्री हनुमान जी सामान्य रूप में एकमुखी ही हैं, इसीलिए इस कवच को महाकवच कहा गया है। जो व्यक्ति श्री एकमुखी हनुमत कवच का विधिवत पाठ करता है या श्रवण करता है, उसे समस्त सांसारिक सुखों के साथ साथ मोक्ष भी प्राप्त होता है। अथ श्री एकमुखी हनुमत कवचम्। एकदा सुखमासीनं शंकरं लोकशंकरं पप्रच्छ गिरिजाकान्तं कर्पूरधवलं शिवम्। पार्वत्युवाच भगवन् देवदेवेश लोकनाथं जगद्गुरो शोकाकुलानां लोकानां केन रक्षा भवेद्ध्रुवम्। संग्रामे संकटे घोरे भूतप्रेतादिके भये दुःखदावाग्निसन्तप्त चेतसां दुःखभागिनाम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि लोकानां हितकाम्यया विभीषणाय रामेण प्रेम्णा दत्तं च यत्पुरा। कवचं कपिनाथस्य वायुपुत्रस्य धीमतः गुह्यन्ते संप्रवक्ष्यामि विशेषाच्छृणु सुन्दरी। ॐ अस्य श्री हनुमत्कवचस्तोत्रमन्त्रस्य श्री रामचन्द्र ऋषिः, अनुष्टुप् छन्दः, श्री महावीरो हनुमान देवता, मारुतात्मज इति बीजम्। ॐ अञ्जनीसूनुरिति शक्तिः। ॐ ह्रैं ह्रीं ह्रौं इति कवचम्। स्वाहा इति कीलकम्। लक्ष्मणप्राणदाता इति बीजम्। मम सकलकार्यसिद्ध्यर्थे जपे विनियोगः। अथ न्यासः। ॐ ह्रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनीसूनवे हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुसुतात्मने शिखायै वखट्। ॐ वज्रदेहाय कवचाय हुं। ॐ रामदूताय नेत्रत्रयाय वौखट्। ॐ ब्रह्मास्त्रनिवारणाय अस्त्राय फट्। ॐ रामदूताय विद्महे कपिराजाय धीमहि तन्नो हनुमान् प्रचोदयात्। ॐ हूं फट् इति दिग्बन्धः। ॐ ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखप्रशस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचियुतं चारुवीरासनस्थं मौञ्जीयज्ञोपवीतारुणरुचिशिखा शोभितं कुण्डलाङ्गं भक्तानामिष्टदं तं प्रणतमुनिजनं वेदनादप्रमोदं ध्यायेद्देवविधेयं प्लवगकुलपतिं गोष्पदीं भूतवार्धिम्। वज्रांगं पिंगकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्धकर्मकुशलं पारावारपराक्रमं वामहस्ते महावृक्षं दशास्य करखण्डनम् उद्यद्दक्षिणदौर्दण्डं हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजेत्। उद्यदादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम्। अपराजित नमस्तेस्तु नमस्ते रामपूजितः। प्रस्थानं च करिष्यामि सिद्धिर्भवतु मे सदा। यो वारान्निधिमल्पपल्वलमिवोल्लङ्घ्य प्रतापान्वितो वैदेही घनशोकतापहरणो वैकुण्ठतत्त्वप्रियः। अक्षाद्यूर्जितराक्षसेश्वरमहादर्पापहारी रणे सोऽयं वानरपुङ्गवोऽवतु सदा युष्मान् समीरात्मजः। वज्राङ्गं पिङ्गकेशं कनकमयलसत्कुण्डलाक्रान्तगण्डं नानाविद्याधिनाथं करतलविधृतं पूर्णकुम्भं दृढं च भक्ताभीष्टाधिकारं विदधति च सदा सर्वदा सुप्रसन्नं। त्रैलोक्यं त्राणकारं सकलभुवनगं रामदूतं नमामि। उद्यल्लाङ्गुलकेशं प्रलयजलधर भीममूर्तिं कपीन्द्रं वन्दे रामाङ्घ्रिपद्मभ्रमरपरिवृतं तत्त्वसारं प्रसन्नं। वज्राङ्गं वज्ररूपं कनकमयलसत् कुण्डलाक्रान्तगण्डं दम्भोलिस्तम्भसारप्रहरणविकटं भूतरक्षोधिनाथं वामे करे वैरभयं वहन्तं शैलं च दक्षे निजकण्ठलग्नं दधानमासाद्य सुवर्णवर्णं भजे ज्वलत्कुण्डलरामदूतम्। पद्मरागमणिकुण्डलत्विषापाटलीकृतकपोलमण्डलं दिव्यगेहकदलीवनान्तरे भावयामि पवमाननन्दनम्। ईश्वर उवाच इति वदति विशेषाद्राघवो राक्षसेन्द्रम् प्रमुदितवरचित्तो रावणस्यानुजो हि रघुवरवरदूतं पूजयामास भूयः स्तुतिभिरतिकृतार्थं स्वं परं मन्यमानः। वन्दे विद्युद्वलयसुभगं स्वर्णयज्ञोपवीतं कर्णद्वन्द्वे कनकरुचिरे कुण्डलं धारयन्तम्। उच्चैर्हृष्यद्युमणिकिरणो श्रोणिसम्भाविताङ्गं सत्कौपीनं कपिवरवृतं कामरूपं कपीन्द्रं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं सततं स्मरामि। ॐ नमो भगवते हृदयाय नमः। ॐ आञ्जनेयाय शिरसे स्वाहा। ॐ रुद्रमूर्तये शिखायै वखट्। ॐ रामदूताय कवचाय हुं। ॐ हनुमते नेत्रत्रयाय वौखट्। ॐ अग्निगर्भाय अस्त्राय फट्। ॐ नमो भगवते अङ्गुष्ठाभ्यां नमः। ॐ वायुसूनवे तर्जनीभ्यां नमः। ॐ रुद्रमूर्तये मध्यमाभ्यां नमः। ॐ वायुसूनवे अनामिकाभ्यां नमः। ॐ हनुमते कनिष्ठिकाभ्यां नमः। ॐ अग्निगर्भाय करतलकरपृष्ठाभ्यां नमः। अथ मंत्र उच्यते। ॐ ऐं ह्रीं श्रीं ह्रां ह्रीं ह्रैं ह्रौं ह्रः। ॐ ह्रीं ह्रौं ॐ नमो भगवते महाबलपराक्रमाय भूत प्रेत पिशाच शाकिनी डाकिनी यक्षिणी पूतनामारी महामारी यक्ष राक्षस भैरव बेताल ग्रह राक्षसादिकं क्षणे हन हन भञ्जय भञ्जय मारय मारय शिक्षय शिक्षय महामाहेश्वर रुद्रावतार हुं फट् स्वाहा। ॐ नमो भगवते हनुमदाख्याय रुद्राय सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु ह्रां ह्रीं रुं ठं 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 फट् स्वाहा। ॐ नमो भगवते अञ्जनीगर्भसम्भूताय रामलक्ष्मणानन्दकराय कपिसैन्यप्रकाशनाय पर्वतोत्पाटनाय सुग्रीवसाधकाय रणोच्चाटनाय कुमारब्रह्मचारिणे गम्भीरशब्दोदयाय ॐ ह्रां ह्रीं ह्रूं सर्वदुष्टनिवारणाय स्वाहा। ॐ नमो हनुमते सर्वग्रहान् भूतभविष्यद्वर्तमानान् दूरस्थान् समीपस्थान् सर्वकालदुष्टदुर्बुद्धीनुच्चाटयोच्चाटय परबलानि क्षोभय क्षोभय मम सर्वकार्यं साधय साधय। हनुमते ॐ ह्रां ह्रीं ह्रूं फट् देहि शिवं सिद्धं ह्रां ह्रीं ह्रूं ह्रौं ॐ स्वाहा। ॐ नमो हनुमते परकृतयन्त्रमन्त्रपराहङ्कार भूतप्रेत पिशाच परदृष्टि सर्वविघ्नदुर्जनचेटकविद्या सर्वग्रहान् निवारय निवारय वध वध पच पच दल दल किल किल सर्वकुयन्त्राणि दुष्टवाचं फट् स्वाहा। ॐ नमो हनुमते पाहि पाहि एहि एहि सर्वग्रहभूतानां शाकिनी डाकिनीनां विषमदुष्टानां सर्वान् विषयान् आकर्षय आकर्षय मर्दय मर्दय भेदय भेदय मृत्युमुत्पाटयोत्पाटय शोषय शोषय ज्वल ज्वल प्रज्वल प्रज्वल भूतमण्डलं प्रेतमण्डलं पिशाचमण्डलं निराशय निराशय भूतज्वर प्रेतज्वर चातुर्थिकज्वर विषमज्वर माहेश्वर ज्वरान् छिन्धि छिन्धि भिन्धि भिन्धि अक्षिशूल वक्षशूल शिरोभ्यन्तरशूल गुल्मशूल पित्तशूल ब्रह्मराक्षसकुलपरकुल नागकुलविषं नाशय नाशय निर्विषं कुरु कुरु फट् स्वाहा। ॐ ह्रीं सर्वदुष्टग्रहान् निवारय स्वाहा। ॐ नमो हनुमते पवनपुत्राय वैश्वानरमुखाय हन हन पापदृष्टिं षण्डदृष्टिं हन हन हनुमदाज्ञया स्फुर स्फुर स्वाहा। श्रीरामचन्द्र उवाच। हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः प्रतीच्यां पातु रक्षोघ्नः उत्तरस्यामब्धिपारगः ऊर्ध्वमूर्ध्वगः पातु केशरी प्रियनन्दनः अधश्च विष्णुभक्तस्तु पातु मध्यं च पावनि अवान्तरदिशः पातु सीताशोकविनाशनः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरं सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः। भालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं। नेत्रे छायापहारी च पातु नः प्लवगेश्वरः। कपोलौ कर्णमूले तु पातु श्रीरामकिङ्करः। नासाग्रमञ्जनीसूनुर्वक्त्रं पातु हरीश्वरः। वाचं रुद्रप्रियः पातु जिह्वां पिङ्गललोचनः। पातु दन्तान् फाल्गुनेष्टश्चिबुकं दैत्यप्राणहृत्। पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः। भुजौ पातु महातेजा करौ तु चरणायुधः। नखान्नखायुधः पातु कुक्षिं पातु कपीश्वरः। वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः। लङ्काविभञ्जनः पातु पृष्ठदेशे निरन्तरं। नाभिं च रामदूतस्तु कटिं पात्वनिलात्मजः। गुह्यं पातु महाप्राज्ञः सक्थिनी च शिवप्रियः। उरू च जानुनी पातु लङ्काप्रासादभञ्जनः। जङ्घे पातु महाबाहुर्गुल्फौ पातु महाबलः। अचलोद्धारकः पातु पादौ भास्करसन्निभः। पादान्ते सर्वसत्त्वाढ्यः पातु पादाङ्गुलीस्तथा। सर्वाङ्गानि महाशूरः पातु रोमाणि चात्मवान्। हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः। स एव पुरुषः श्रेष्ठो भुक्तिं मुक्तिं च विन्दति। त्रिकालमेककालं वा पठेन्मासत्रयं सदा। सर्वान् रिपून् क्षणे जित्वा सपुमान् श्रियमाप्नुयात्। मध्यरात्रे जले स्थित्वा सप्तवारं पठेद्यदि। क्षयापस्मारकुष्ठादि तापत्रयनिवारणम्। आर्किवारे अश्वत्थमूले स्थित्वा पठति यः पुमान्। अचलां श्रियमाप्नोति संग्रामे विजयी भवेत्। यः करे धारयेन्नित्यं स पुमान् श्रियमाप्नुयात्। विवाहे दिव्यकाले च द्यूते राजकुले रणे। भूतप्रेतमहादुर्गे रणे सागरसंप्लवे। दशवारं पठेद्रात्रौ मिताहारी जितेन्द्रियः। विजयं लभते लोके मानवेषु नराधिपः। सिंहव्याघ्रभये चोग्रे शरशस्त्रास्त्रयातने। शृङ्खलाबन्धने चैव कारागृहकारणे। कायस्थं वह्निदाहे च गात्ररोगे च दारुणे। शोके महारणे चैव ब्रह्मग्रहविनाशने। सर्वदा तु पठेन्नित्यं जयमाप्नोत्य संशयम्। भूर्जे वा वसने रक्ते क्षौम्ये वा तालपत्रके। त्रिगन्धेन अथवा मस्या लिखित्वा धारयेन्नरः। पञ्चसप्तत्रिलोहैर्वा गोपितं कवचं शुभं। गले कट्यां बाहुमूले कण्ठे शिरसि धारितं। सर्वान् कामान् वाप्नोति सत्यं श्रीरामभाषितम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः। आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। ॐ हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः। रामेष्टः फाल्गुनसखः पिङ्गाक्षो अमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापका।